ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां स्तुतिनिन्दयोः अर्थवादपदैः लक्षणा कथं सम्पादनीया इत्यस्मिन् स्थले यत्र शक्यार्थशाब्दबोधसम्बन्धादेव लक्षणा वायुर्वैक्षेपिष्ठादेव इत्यादौ कथमिति दृष्ट्वा पुनः यत्र अयोग्यतानिश्चयः वर्तते तत्र प्राथमिकशाब्दबोधः एव न भवति। तादृशस्थले कथमिति चेत् गौणीवृत्तिं स्वीकृत्य प्राथमिकशाब्दबोधं सम्पाद्य पुनः स्तुतिलक्षण इति अंशः निरूपितः। तत्र व्याख्यानं क्वचित् इति पदेन सूचितमर्थं विशदीकर्तुं स्थलान्तरे लक्षणाप्रकारं निरूपयति। बहुपूर्वं स्तुतिनिन्दे क्वचित् वायुर्वैक्षेपिष्ठ इति एवमुक्तमस्ति। अतः तेन कश्चन अर्थः सर्वत्र नास्ति, अन्यस्मिन् स्थले अन्यथापि भवितुमर्हति इत्यंशः द्योतितः। तद्विशदीकर्तुं स्थलान्तरे लक्षणाप्रकारं निरूपयति यत्र त्रुटिः। एतादृशशाब्दबोधः वायुर्वैक्षेपिष्ठ इत्यत्र प्रदर्शितरीत्या प्राथमिकशाब्दबोधः, न एतादृशशाब्दबोधः इति। वायुर्वैक्षेपिष्ठदेवता इत्यस्मिन् स्थले यथा प्राथमिकशाब्दबोधः उक्तः तद्वदत्र न भवति इत्यर्थः। इत्यादावित्यादिपदेन यजमानः एककपालः इत्यादेर्ग्रहणम्। यजमानः प्रस्तरः इत्यादौ इत्यादिशब्दः अस्ति। आदिशब्देन यजमानः एककपालः इत्यस्य ग्रहणं कर्तुं शक्यते। यजमानकार्येति तत्र यजमानकार्यकारित्वसमानजातीयकार्यकारित्वरूपगुणयोगेन इति यजमान तदत्र उच्यते। साङ्गप्रदानस्य यजमानकार्यतया प्रस्तरस्यापि यजमानकार्यत्वात् अस्ति प्रस्तरे यजमानकार्यकरत्वम्। साङ्गं प्रदानं यजमानस्य कार्यमस्ति। साक्षात् कर्तृत्वं वा भवतु प्रयोजककर्तृत्वं वा भवतु, साङ्गं प्रधानं यजमानस्यैव कार्यमस्ति। तर्हि प्रस्तरस्यापि यजमानकार्यत्वमस्ति एव, यजमानकार्यकरत्वं सम्भाव्यते एव इत्येवम् अभिप्रायः। प्रस्तरः वेद्यां हविरासादनार्थम् आस्तरितः दर्भमुष्टिः। प्रस्तरो नाम कः इति चेत् दर्भविशेषः। वेद्यां हविषाम् आसादनार्थं केचन दर्भाः आस्तीर्णाः वर्तन्ते। तत्र विजातीयः दर्भः एव, विजातीय नाम तत्र अनेके दर्भाः वर्तन्ते, सर्वेषां प्रस्तरः इति नार्थः। अपि तु तत्र जुहूपभृतोः अधः ये दर्भाः भवन्ति साक्षात् अधः ते प्रस्तरः इत्येवं सामान्यतः उच्यते। अतः आस्तरितः प्रस्तरितः यः हविरासादनार्थं प्रस्तरितः यः दर्भविशेषः सः प्रस्तरः गौणमिति। गौणमङ्गीकृत्य अस्ति। न च गौणं नाम कः इत्यादि उच्यते। न च अध्यारोपितार्थवृत्तित्वं गौणत्वं लोके प्रसिद्धम्। वस्तुतः अर्थः तथा नास्ति, तथापि एवम् आरोपः क्रियते। तस्मिन् स्थले अयं शब्दः गौणः इत्युच्यते। यथा सिंहश्चैत्रः इत्युच्यते चेत् सिंहत्वस्य देवदत्तादौ आहार्यारोपात् सिंहश्चैत्रः इत्येवमिति उच्यते। वस्तुतः चैत्रे सिंहत्वं नास्ति, कालिकसम्बन्धेनापि नास्ति नित्यत्वात् आत्मनः। अस्तु, सिंहत्वं वस्तुतः चैत्रादौ नास्ति, तथापि सिंहश्चैत्रः इत्यनेन सिंहाभिन्नः इत्येवम् अंशः तत्र द्योतितो भवति। अतः सिंहत्वस्य तत्र आहार्यारोपः अस्ति। इदमेव अध्यारोपितः यः अर्थः तद्वृत्तित्वम्। एवं तु वेदे न इदं तु लोके वक्तुं शक्यते, यतोहि तत्र इच्छा अपेक्षते। अविद्यमानमपि तथा अस्ति इत्येव। आहार्यं नाम इच्छाजन्यं ज्ञानं भवति। बाधकाले इच्छाजन्यं ज्ञानम् आहार्यज्ञानं भवति। तत्र इच्छा इति वक्तुं वेदे कश्चित् पुरुषः न अङ्गीक्रियते। न हि वेदे तत् सम्भवति आरोपकपुरुषाभावादिति वाच्यम्। तत्र उच्यते विनाप्यारोपं सिंहशब्दस्य सादृश्यमात्रविवक्षया देवदत्तादौ लोककाव्ययोः प्रयोगदर्शनम्। भवदुक्तं सम्यक्, परन्तु तत्र आरोपं विनापि सादृश्यमात्रविवक्षया लोके वा काव्ये वा सिंहशब्दः चैत्रादिपदसामानाधिकरणेन दृष्टः इति वक्तुं शक्यते। सादृश्यविवक्षया एवं प्रयोगः अस्ति।
तदेव अत्र उपपद्यते। तर्हि गौणत्वं नाम किम् इति चेत् स्वशक्यगुणसमानजातीयगुणयोगनिमित्तत्वं गौणत्वं। स्वं पदं यस्य शब्दस्य गौणीवृत्तिः स्वीक्रियते तत्पदं तस्य शक्यः यः गुणः अथवा शक्यसम्बन्धी यः गुणः शक्यः गुणः इति न भवति क्षन्तव्यः तादृशशक्यसम्बन्धी यः गुणः तादृशगुणसमानजातीयः अपरः गुणः अन्यत्र विद्यमानः तद्योगः तत्सम्बन्धः अन्यस्मिन् पदार्थे वर्तते एतन्निमित्तीकृत्य गौणीवृत्तिः यत्र उपपाद्यते इति तदेव अत्र सिंहो देवदत्तः इत्यादौ समन्वयः प्रदर्श्यते सिंहनिष्ठक्रूरत्व सिंहः स्वशक्यार्थः सिंहः सिंहत्वं वा तत्सम्बन्धी यत् क्रूरत्वं गुणः तत्समानजातीयक्रूरत्वं समानजातीयगुणमिति अपरं क्रूरत्वं तद्योगः चैत्रादौ अस्ति एवं सिंहपदस्य देवदत्ते प्रवृत्तेः सिंहो देवदत्तः इत्यत्र लक्षणसमन्वयः एवं रूपेण गौणी या अस्ति तस्याः अत्र समन्वयः प्रदर्शयितुं शक्यते न च गौण्याः लक्षणातः न भेदः इति वाच्यं गौण्याः लक्षणातः भेदः एव नास्ति लक्षणायामेव गौणी अन्तर्भवति इदं पुनः किमर्थं लक्षणान्तरं प्रतिपाद्येवं तावत् तत्र निरूप्यते इति चेत् उच्यते स्वशक्यवृत्तिगुणानामेव यत्र सम्बन्धित्वेन रूपेण बोधः तत्र लक्षण क्रूरत्वादिना बोधे तु गौणी इति तयोर्भेदात् ईषद्भेदः अस्ति यत्र स्वशक्यवृत्तिगुणाः वर्तन्ते ते गुणाः सम्बन्धित्वेन रूपेण यदि बुध्यन्ते चेत् तत्र लक्षण सम्बन्धित्वेन रूपेण बोधस्तेत् लक्षण तत्त्वेन क्रूरत्वेन यदि बुध्यन्ते चेत् क्रूरत्वत्वेन क्रूरत्वं तत्र बुध्यते चेत् सा गौणीवृत्तिः इत्येवम् अनयोः भेदः वक्तुं शक्यते यथा गङ्गायां घोषः इत्यस्मिन् स्थले गङ्गाशब्देन तीरं लक्ष्यते यदि गङ्गासम्बन्धी तीरे घोषः इत्यदि उच्यते तर्हि लक्षण गङ्गासंयुक्ते तीरे घोषः इत्यदि उच्यते तर्हि गौणी इत्येवं भेदः अस्ति ते च गुणाः षड्विधाः तत्सिद्धिपेटिकाधिकरणे प्रतिपादिताः षड्विधाः गुणाः तत्सिद्धिः जातिः सारूप्यं प्रशंसा भूमा लिङ्गसमवायः इत्येवं रूपेण षट् निमित्तानि वर्तन्ते षड् तादृशगुणाः वर्तन्ते इत्येवं षड्विधाः तत्सिद्धिपेटिका अधिकरणे तत्सिद्ध्यादि षट्सु अधिकरणेषु अयं विचारः प्रतिपादितः अस्ति शाब्दबोध उत्तरमिति वाक्यजन्य यजमानः प्रस्तरः इति वाक्यजन्य शाब्दबोधोत्तरमित्यस्ति यजमानाभेदः प्रस्तरे बाधितः वस्तुतः समानविभक्तिरस्ति चेत् अभेदः प्रतीयते स च बाधितः अतः गौणीवृत्तिराश्रिता तेन यजमानकार्यकारित्वसमानजातीय कार्यकारी अभेदः प्रस्तरे सिद्ध्यति यजमानकार्यकारित्वसजातीयं यत् कार्यकारित्वं तादृशकार्यकारित्वाश्रयः यः कार्यकारी तदभेदः प्रस्तरे सिद्ध्यति इत्यस्ति अतः तदभिन्नः प्रस्तरः इति बोधो जायते तदुत्तरमित्यर्थः तदभिन्नः प्रस्तरो नाम सामान्यतः साक्षादभेदः बाधितः एवञ्च एवं रूपेण लक्षणं गौणीम् अङ्गीकृत्यापि अभेदः वक्तुं न शक्यते अस्याख्यम् अध्याहर्तुमित्यग्रे अस्ति इदानीं सामान्यतः उक्तं तद् अभिन्नः प्रस्तरः इति बोधो जायते तादृशबोधात् अनन्तरं तेन वाक्येन लक्षणा तेन वाक्येन बलवदनिष्ठ अननुबन्धित्वरूपस्तुतिलक्षण इत्यस्ति अत्र उच्यते यजमानः प्रस्तरः यजमानः एककपालः इत्यादि वाक्येन स्तुतौ लक्षणा स्वीकर्तुं शक्यते स्तुतिलक्षणे इति प्रस्तर एककपालयोरपि यजमानवत् कर्तृत्वाविशेषेण यागाख्यकार्यनिरूपित एकधर्मयोगेन प्रस्तर यजमाननिष्ठकरणत्वयोः साजात्यात् यजमाननिष्ठकार्यकर्तृत्वसमानजातीय कार्यकर्तृत्वाख्यगुणयोगेन गौणलक्षणया प्रस्तरैककपालपदसामानाधिकरण्य उपपत्त्या अवान्तरवाक्यार्थसम्भवात् पश्चात् स्तुतिलक्षणा निर्वाह्य इति भावः कथं स्तुतिलक्षण इत्यादि सम्यक् प्रतिपादितमस्ति परस्तर एककपालयोरपि यजमानवत् कर्तृत्वाविशेषेण यथा यजमानः कर्ता प्रस्तरः अपि किञ्चित् कार्यं करोति प्रस्तरस्यापि क्वचित् कर्तृत्वं वर्तते एव
कर्तृत्वं नाम तत्र अधिकरणत्वादिकमस्ति चेदपि कर्तृत्वमिति तादृश यथा स्थाली पचति स्थाल्यां पचति इत्यादि अस्ति चेदपि स्थाली पचति इति प्रयोगः इष्यते तद्वदत्र उपपादयितुं शक्यते प्रस्तरे तत्र जुहूपभृतोः आसादनमस्ति इति कृत्वा तादृश आसादनं प्रति प्रस्तरः कृतः प्रस्तरः आसादयति यतः स्थाल्यां पचति इत्यत्र स्थाली पचति तद् अत्र प्रस्तरे आसादयति इत्यत्र प्रस्तरः आसादयति इत्यपि वक्तुं शक्यते एतादृशकर्तृत्वम् अस्त्येव अधिकरणत्वादिकम् अस्त्येव अतः यागाख्यकार्यनिरूपितत्व एकधर्मयोगेन यागाख्यं यत् कार्यं तन्निरूपितं कर्तृत्वं यथा यजमानस्य अस्ति तद्वत् तत्र प्रस्तरस्य अप्यस्ति इति कृत्वा प्रस्तरयजमाननिष्ठकरणत्वयोः साजात्यात् इदञ्च करणत्वं सामान्यतः कर्तृत्वादि सर्वं करणाकाङ्क्षापूर्वकमिति करणत्वव्यवहारः प्रस्तरस्य अधिकरणत्वं यजमानस्य कर्तृत्वम् इत्येवं सर्वं करणत्वेनैव अनुयन्ते इति तादृशकरणत्वसाजात्यात् यजमाननिष्ठकार्यकर्तृत्वसमानजातीयकार्यकर्तृत्वाख्यगुणयोगेन एतादृश गुणः गुणसम्बन्धः अस्ति इति कृत्वा गौणलक्षणया प्रस्तर एककपालसामानाधिकरण्य उपपत्त्या गौण्या इदानीं सामानाधिकरण्यम् उपपादितं सामानाधिकरण्यं नाम यजमानः प्रस्तरः इत्यत्र अभेदः शक्यार्थमादाय अभेदः बाधितः आसीत् गौणीं स्वीकृत्य अभेदः उपपादितः सामानाधिकरण्यम् उपपादितं तादृश अवान्तरवाक्यार्थः सम्भवति अयोग्यतानिश्चयः इदानीं नास्ति गौणी स्वीकृता अस्ति इति कृत्वा पश्चात् स्तुतिलक्षणा निर्वाह्ये इत्येवम् अभिप्रायः न चेति न च यजमानपदे गौणीमनङ्गीकृत्य इति पक्षः न चेति गौणवृत्त्याश्रयणेन अवान्तरवाक्यार्थस्वीकारे अयं दोषोपन्यासः न च इत्यादि भवता प्रथमतः गौणीवृत्तिं स्वीकृत्य सामानाधिकरण्यमुपपाद्य अवान्तरवाक्यार्थबोधं सम्पाद्य पश्चात् स्तुतो लक्षणा स्वीक्रियते तत्र अस्माभिर्दोषः विधीयते एवं सुबन्तयोः परस्परमन्वयाभावे न क्षन्तव्य इदं न पूर्वं न चेति गौणवृत्त्याश्रयणेन अवान्तरवाक्यार्थः मास्तु क्षन्तव्यः अत्र पूर्वम् वक्तव्यमासीत् मया गौणवृत्त्याश्रयणेन अवान्तरवाक्यार्थः मास्तु अभेदान्वयस्य अयोगे यजमानपदे अभिमतप्राशस्त्यलक्षणः स्वीक्रियताम् लक्षितस्य प्राशस्त्यस्य प्रस्तरे अन्वयः स्वीक्रियताम् इति भावः गौणीं वृत्तिं स्वीकृत्य पुनः अवान्तरशाब्दबोधादिकं सम्पाद्य भवता लक्षणस्तुतौ लक्षणा स्वीक्रियते आरम्भे एव स्तुतौ लक्षणा भवतु गौणीवृत्तिरेव मास्तु गौणवृत्त्याश्रयणेन अवान्तरवाक्यार्थः मास्तु अभेदान्वयस्य अयोगे अभेदः न भवति इति भवता उच्यते मास्तु यजमानपदे अभिमतं यत् प्राशस्त्यं तदेव स्वीक्रियताम् लक्षितस्य प्राशस्त्यस्य प्रस्तरेण सह अन्वयः भवतु प्राशस्त्याभिन्नः प्रस्तरः इत्येवं भवतु इति चेत् तत्र उच्यते गौणीं नाम गौणवृत्तिम् अनङ्गीकृत्यैव इदमेव अत्र कल्पे लाघवमिति भावः अत्र पुनः गौण्या कश्चन अर्थः उन्नेयः अवान्तरशाब्दबोधसम्पादनीयः पुनः स्तोलक्षण इत्यादि गौरवं तदपेक्षया अत्र लाघवमस्ति इत्येवं लक्षणां यजमानपदे लक्षणाम् अङ्गीकृत्य यजमानपदे बलवदनिष्ठ अननुबन्धित्वलक्षणाम् अङ्गीकृत्य इत्येवं तस्य लक्षितस्य बलवदनिष्ठ अननुबन्धित्वरूपप्राशस्त्यस्य प्रस्तरे अन्वयः भवतु इत्येवम् अन्वयः इति प्रशस्तः प्रस्तरः इत्यर्थः सिद्ध्यति इति भावः किं रूपेण अन्वयः भवतु किमर्थं गुरुभूतरीतिः आश्रीयते गौणवृत्त्यनङ्गीकारे लक्षणैव न प्रसरति निमित्ताभावादित्याशयेन समाधत्ते यजमानपदस्य प्रस्तरवृत्तिनिरुक्तस्तुतिलक्षणायां शक्यसम्बन्धः भावानिति तदेव गौणवृत्तिरिति न स्वीक्रियते लक्षणा एव भवता प्राशस्त्यलक्षणापि वक्तुं न शक्यते यतोहि निमित्ताभावः प्राशस्त्यार्थं कश्चन गुणः अपेक्षते निमित्तम् अपेक्षते तद्विना कथं तत्र प्राशस्त्यं लक्षयितुं शक्यते निमित्तमेव नास्ति प्राशस्त्यलक्षणार्थं प्राशस्त्यलक्षण एव न भवति इत्येवं यथा कथञ्चित् सम्बन्धपरिकल्पने तु भाट्टसिद्धान्तः व्याकुप्येत इत्याह अस्मन् मते कथञ्चित् तत्र सम्बन्धः उन्नेतुं शक्यते एव तादृश यजमानसम्बन्धी
यः वर्तते तादृश यागे उपयुज्यमान बर्हिर्वृत्ति सम्बन्धेन प्राशस्त्यं लक्षयितुं शक्यते एव इति चेत् भाट्टसिद्धान्तव्याकोपः स्यात्। सुबन्तानां परस्परमन्वयः नास्ति। अतः अस्मन्मते इत्येवं प्रथमाविभक्त्यर्थविचारे वक्ष्यमाणरीत्याः सुबन्तयोः परस्परे इति। अग्रे द्वितीयभागे प्रथमाविभक्तिनिरूपणकाले सुबन्तयोः परस्परमन्वयः नास्ति इत्यादि निरूप्यते। तत्काले अयं विचारः स्पष्टतया उच्यते इति। तदुत्तरकाले द्वितीय न च इति न चैवं तात्पर्य अविषयीभूतशाब्दबोधदशायाम् इत्यादि गौणवृत्त्याश्रयणेन अवान्तरवाक्यार्थस्वीकारे अयं दोषोपन्यासः। भवता सिद्धान्ते यथा स्वीक्रियते तत्र पुनः भवतां श्रमः अस्ति इति। गौणवृत्तिः आश्रीयते पुनः अवान्तरवाक्यार्थोऽपि स्वीक्रियते तत्काले भवतामपि मम पक्षे यः आपादितः दोषः तद् भवतामपि पक्षे अस्ति एव। एवं सुबन्तयोः परस्परमन्वयाभावे न चैवं सुबन्तयोः परस्परमन्वयः नास्ति तर्हि सिद्धान्तेऽपि दोषः अस्ति। स्थिर्भवन्ति परः इत्यादि कात्यायनवचनमनुसृत्याः अध्याहृत अस्ति इति। अध्याहृत अस्याख्यात अर्थ एव उभयोः अन्वयेन इत्यस्ति। सिद्धान्तः अत्र उक्तः अस्ति इति अध्याह्रियते। उभयोः अन्वयः इति यजमानकार्यकारित्वसमानजातीयकार्यकरस्य यजमानपदगौणार्थस्य परस्तरस्य च उभयोः अस्याख्यातार्थे अन्वयः वक्तुं शक्यते अन्वयेन इति। तथा च कार्यकरवृत्तिसत्ताश्रयत्वं प्रस्तरवृत्तिसत्ताश्रयत्वमित्यवान्तरवाक्यजन्यो बोधः इति भावः। प्रस्तर सत्ताश्रयत्वमिति द्विवारं वक्तव्यमिति नास्ति। सत्ताश्रयत्वं तादृशकार्यकारिवृत्तिसत्तानिरूपितं प्रस्थनिरूपितं च इत्येवम् उच्यते चेदलं तर्हि तयोरभेदः न प्रतीयेत इत्यतः परस्परमान्वयस्य इति अरुणैकाहिनी न्यायेन इति भावः। परस्परान्वयस्य पार्ष्ठिकत्वात् अभेदबोधः इत्यादिकं सर्वं पार्ष्ठिकम्। अत्र तु साक्षात् तु न प्रतीयते। तत्र उदाहरणं दृष्टान्तः अरुणैकहायिनी न्याय अरुणय एकहायिन्यपिङ्गाक्ष इत्यादौ आरण्यस्य तत्र एकहायिन्याम् अन्वयो नास्ति कारकाणाम् अनन्वयात् परस्परं प्रतीतिस्तु भवति एकहायिन्यम् आरुण्यमस्ति इति प्रतीयते परन्तु सः पार्ष्टिकबोधे विषयः इत्येवम्। तदुत्तरकाले अध्याहृताख्यातपदेन वाक्येन शाब्दबोधे जनिते पश्चात्तल्लक्षितप्राशस्त्यस्य विधावन्वये शाब्दबोधे अवान्तरशाब्दबोधे जाते गौणार्थं स्वीकृत्य अवान्तरशाब्दबोधः प्रथमतः उपपादनीयः पश्चात् तादृश अवान्तरशाब्दबोधात् अनन्तरं लक्षिते इति वाक्यलक्षिते इत्यर्थः। तत्र वाक्ये लक्षण समग्रस्य वाक्यस्य लक्षणा स्वीक्रियते। तदुत्तरकाले विधौ लक्षितप्राशस्त्यस्य विधावन्वयः विधिश्च कीदृशः इति चेत् प्रस्तरमुत्तरं बर्हिषः साधयति इति वाक्यीय साधनविधौ बर्हिरुपस्थापनविधौ इत्यर्थः। प्रस्तरम् उत्तरं बर्हिषः साधयति बर्हिषः उत्तरम् ऊर्ध्वभागे प्रस्तरं साधयति इत्यर्थः। एवञ्च प्रस्तरम् उत्तरं बर्हिषः साधयति इति विध्येकवाक्यतया बर्हिरुपरि स्थापनविधिस्तावकः यजमानः प्रस्तरः इत्यर्थवादः। इति विध्येकवाक्यत्वम् अङ्गीकृत्य बर्हिषः उपरि स्थापनविधिर्यः वर्तते तादृशविधेः अयमर्थवादः यजमानः प्रस्तरः इत्यादि। यजमानपदं तु गौण्यावृत्त्या प्रस्तरस्तावकमिति बोध्यम् अंशः अत्र निरूपितः। तदुत्तरकाले वाक्यस्य लक्षण इत्यादिकं मास्तु पदेनैव पुनः प्राशस्त्यं लक्षयित्वा अन्वयः भवतु इत्यादि अत्र निरूपणमस्ति। वाक्यस्य स्तुतिलक्षकत्वसमर्थनम्। इदानीं वाक्येन स्तुतिः पदेनैव भवतु इत्येवं विचारः अस्ति अत्र खण्डे तु वाक्येनैव स्तुतिर्लक्ष्यते इत्यंशः समर्थ्यते।
न चैवं पश्चादपि यजमानपदेनैव प्राशस्त्यवन्तं लक्षयित्वा तस्य पार्ष्ठिकान्वयलभ्य परस्परसम्बन्धाङ्गीकारेण अध्याहृत आख्यातार्थे एव उभयान्वयः भवतु इति एकः पक्षः। न चैवं स्तु भवदुक्तरीत्या किं भवतु प्रथमतः अत्र यजमानशब्दस्य एतद् यजमानकार्यकारित्वरूप अर्थे लक्षणा भवतु गौणी भवतु। गौण्यनन्तरं तादृशगुणयोगः अस्ति निमित्तमस्ति इति कृत्वा स्तुतिः अपि लक्ष्यतां। परन्तु तत्काले पश्चादपि प्रथमतः गौण्या वृत्त्या शाब्दबोधं सम्पाद्य अवान्तरवाक्यार्थं सम्पाद्य पश्चात् अवान्तरवाक्यार्थादनन्तरं यजमानपदेनैव प्राशस्त्यवन्तं लक्षयित्वा वाक्यस्य लक्षण इति मास्तु यजमानपदेनैव प्राशस्त्ये लक्षणा भवतु। अवान्तरवाक्यार्थः भवतु अवान्तरवाक्यार्थादनन्तरं प्राशस्त्ये एव लक्षणा भवति। यजमानपदस्यैव प्राशस्त्ये लक्षणा भवति। यजमानपदेनैव प्राशस्त्यवन्तं लक्षयित्वा तस्य पार्ष्ठिकान्वयलभ्य परस्परसम्बन्धाङ्गीकारेण तस्य च प्राशस्त्यस्य अस्त्याख्यातार्थे अध्याहृत अस्त्याख्यातार्थेव अन्वयः भवतु। पार्ष्ठिकबोधे तु अत्र प्रस्तरे अन्वयः वक्तुं शक्यते। अतः पार्ष्ठिकान्वयलभ्य परस्परसम्बन्धः अस्ति एव तदङ्गीकारेण अध्याहृताख्यातार्थेव उभयान्वयः भवतु। यजमानपदेन लक्षितं यत् प्राशस्त्यं तस्य अनन्तरं प्रस्तरस्य च उभयोः अपि अध्याहृत आख्यातार्थेव भवतु इत्येवम्। एवमत्र सामान्यतः रीतिः। प्रथमतः यजमानः प्रस्तरः इत्यत्र यजमानशब्दस्य गौणीवृत्तिः स्वीक्रियते। गौण्यावृत्त्या कश्चित् अवान्तर अस्त्याख्यातार्थ अध्याहृत अस्त्याख्यातार्थे उभयोः अन्वयः सम्पाद्यते। अवान्तरवाक्यार्थबोधः कश्चन सञ्जातः। तदुत्तरकाले गुणः लब्धः अस्ति इति कृत्वा गुणो नाम तत्समानजाते कार्यकर्तुम् इत्यादि गुणः लब्धः अस्ति इति कृत्वा पुनः यजमानपदेन प्राशस्त्यं लक्ष्यते। लक्षितस्य प्राशस्त्यस्य पुनः तस्मिन्नेव अध्याहृताख्यातार्थे अन्वयः भवति। उभयोः प्रशस्तः प्रस्तरः इत्येवम् उभयोः अभेदबोधः पार्ष्ठिक अन्वयलभ्यः भवतु इत्येवं तत्र शङ्का अस्ति इति एकः पक्षः। उभयान्वयः भवतु। पूर्वमेव यजमानपदे गौणीगर्भां स्तुतिलक्षणाम् अङ्गीकृत्य तदन्वयोपपत्तेः एकः एव वा शाब्दबोधोऽस्तु कृतं विध्यन्वयेन। अस्मिन्नपि पक्षे प्रथमपक्षे पुनः श्रमः अस्ति इति कृत्वा पूर्वमेव इति द्वितीयः पक्षः आरब्धः। प्रथमपक्षे कः श्रमः इति चेत् प्रथमतः गौण्यावृत्त्या अर्थः उपस्थापनीयः अध्याहृत अस्त्याख्यातार्थे उभयोरन्वयः वक्तव्यः अवान्तरशाब्दबोधः सम्पादनीयः। तदुत्तरकाले पुनः यजमानशब्दस्य प्राशस्त्ये लक्षणा स्वीकर्तव्या। पुनः तस्मिन्नेव अध्याहृताख्यातार्थे पुनः पुनः इति द्विवारम् अन्वयः भवति। अतः तन्मास्तु। अतः पूर्वमेव यजमानपदे गौणीगर्भां स्तुतिलक्षणाम् अङ्गीकृत्य तत्र सकृदुच्चरितन्यायः सकृदेव अर्थम् इदानीं तद् द्विवारम् अर्थबोधं जनयति। एकवारमेव अर्थबोधः जननीयः, अत्र इदानीं द्विवारम् अर्थबोधं जनयति। प्रथमतः यजमानपद गौणार्थस्य कार्यकारित्वसजातीय कार्यकारित्ववतः अन्वयः, तदुत्तरकाले पुनः प्राशस्त्यस्य अन्वयः इत्येवम्। अतः स च सकृदुच्चरितन्याय भङ्ग आपादकः पक्षः अस्ति, पूर्वोक्तः पक्षः इति कृत्वा तत् त्यज्यते। पूर्वमेव अवान्तरवाक्यार्थबोधात् पूर्वमेव यजमानपदे गौणीगर्भां स्तुतिलक्षणाम् अङ्गीकृत्य कः अर्थः? प्रथमतः यजमानशब्दस्य गौण्यवृत्ति अवान्तरबोधात् पूर्वमेव अवान्तरशाब्दबोधात् पूर्वमेव गौण्यावृत्त्या यजमानकार्यकारित्वसजाति कार्यकारित्ववानित्यंशः उपस्थाप्यते गौण्यावृत्त्या। इदानीम् अवान्तरशाब्दबोधात् पूर्वमेव स्तुतो लक्षणा स्वीक्रियते। अतः गौणीगर्भा स्तुतिः। अतः लक्षितलक्षणा भवति तद्वत्। द्विरेफशब्दस्थले द्विरेफपदेन प्रथमतः एतत् भ्रमरमिति पदं लक्ष्यते, तदुत्तरकाले च भ्रमरूप अर्थः लक्ष्यते इति लक्षितलक्षणा भवति, लक्षणाद्वयवत्।
तद्वदत्र प्रथमतः गौणी, तदुत्तरकाले साक्षात् गौणीवृत्ति अर्थ अव्यवहित उत्तरकाले पुनः स्तुतौ लक्षणा स्वीक्रियते। शाब्दबोधात् पूर्वमेव, अवान्तरबोधात् पूर्वमेव अङ्गीकृत्य तदन्वयोपपत्तेः मध्याहृत अस्त्याख्यातार्थे अन्वयः वक्तुं शक्यते उभयोः। एकः एव वा शाब्दबोधोऽस्तु, एवं रीति एव एतादृशीं रीतिमाश्रित्य बोधद्वयम् इत्यादि मास्तु। प्रथमपक्षे तथा आसीत्, सिद्धान्तेऽपि तथा अस्ति। तद् मास्तु, एकः एव वा शाब्दबोधोऽस्तु, कृतं विध्येन विध्यन्वयेन, विध्यन्वयः मास्तु, कृतं नाम अलमित्यभिप्रायः, विध्यन्वयः मास्तु, अत्रैव साक्षात् स्वीक्रियताम्, प्रस्तरे अन्वयः वक्तुं शक्यते। तर्हि विधिना एकवाक्यत्वाभावे सति अस्य कथं तत्र सार्थक्यं, धर्मबोधकत्वम् अपेक्षते। तद् विध्येकवाक्यत्वे सत्येव सम्भवति इति चेत् वाक्यैकवाक्यतयैव तदाकाङ्क्षितपूर्णोपपत्तेः पदैकवाक्यत इति मास्तु, वाक्यैकवाक्यत एव भवतु। यजमानः प्रस्तरः इत्यत्र कश्चन वाक्यार्थः सम्पादितः, प्रशस्तः प्रस्तरः इति तदर्थस्य इदानीं प्रस्तरमुत्तरं महिषः सादीति इत्यनेन विधिना सह वाक्यैकवाक्यता भवतु। अतः तदाकाङ्क्षितपूर्णोपपत्तेः विध्याकाङ्क्षित या इति कर्तव्यताकाङ्क्षा तत्पूर्णं वाक्यैकवाक्यतयापि सम्भवति। अतः किमर्थं तत्र भवद्भिः प्रथमतः बोधं सम्पाद्य तदुत्तरकाले स्तुतो लक्षण इत्याद्युच्यते इति प्रश्नः। किञ्च पदैकवाक्यतापि किमर्थं स्वीक्रियते इति प्रश्नः। तत्र उच्यते वाक्यलक्षणाम् अङ्गीकृत्य एकवाक्यत्वे सम्भवति सति वाक्यभेदस्य अन्याय्यत्वात्। वाक्यलक्षण अस्माकं तु अस्ति एव बोध्यसम्बन्धो लक्षण इति पक्षः अस्ति। तस्मात् वाक्यलक्षणा स्वीकर्तुं शक्यते, वाक्ये शक्तिर्नास्ति चेदपि वाक्यलक्षणा तु स्वीकर्तुं शक्यते। अतः तादृशवाक्यलक्षणम् अङ्गीकृत्य एकवाक्यत्वम् यदि उपपादयितुं शक्यते तर्हि वाक्यभेदः अन्यायः। यद्यपि तैः अपि वाक्यैकवाक्यता उक्ता एव अस्ति, तर्हि एकवाक्यता तैः अपि उक्ता अस्ति, तत्र वाक्यैकवाक्यता स्वीक्रियते चेत् अपि पूर्वं तावत् पृथक् पृथक् वाक्यम् इदानीम् आकाङ्क्षानुरोधेन एकवाक्यतापन्नमिति भवति। अतः तत्र वाक्यभेदः अस्त्येव। एकवाक्यत इत्युच्यते चेदपि वाक्यभेदस्तु अस्त्येव। यथा अहं वदामि, समिधो यजति दर्शपूर्णमासाभ्यां सर्गकामो यजेते इति वाक्यद्वयं भिन्नं भिन्नम्। इदं सर्वैः ज्ञायते। भिन्नं भिन्नम् इदं वाक्यं, वाक्यभेदः अस्ति अत्र, भिन्नवाक्यत्वम् अस्ति चेदपि समिधो यजति इत्थं दर्शपूर्णमासाभ्यां सर्गकामो यजेते इति वाक्यैकवाक्यता स्वीक्रियते न वा प्रकरणानुरोधेन स्वीक्रियते। तर्हि तत्र भिन्नवाक्यत्वं नास्ति इत्यर्थो वा? अस्ति एव, भिन्नवाक्यत्वम् अस्ति एव। समिधो यजते इति पृथक् वाक्यम् अस्ति एव, अनन्तरं दर्शपूर्णमासाभ्याम् इत्यपि पृथक् वाक्यम् अस्ति एव, तन्न निराक्रियते। एतद्द्वयोः मेलनं कृत्वा महावाक्यमपि एकं सञ्जातं, तदपि न निराक्रियते। वाक्यैकवाक्यतायां सत्यां पूर्वस्य वाक्यत्वं गच्छति इति नास्ति। पूर्वं यत् भिन्नवाक्यत्वम् आसीत् तन्न अपगच्छति। पदैकवाक्यतायां सत्यं तन्न भवति इत्यभिप्रायः। अतः भवता वाक्यैकवाक्यतां स्वीकृत्य किमुच्यते? अन्यत् किञ्चित् वाक्यान्तरं सम्पादितं सत्यं, परन्तु पूर्वतनीयोः वाक्ययोः भिन्नं वाक्यत्वम् अपगच्छति वा? नापगच्छति। तस्मात् वाक्यभेदः अस्ति एव। पदैकवाक्यतायां सत्यं तथा न भवति। पदैकवाक्यतायाम् एकमेव वाक्यमिति भवति इत्येवं। पुनः पूर्वपक्षे शङ्कते, न च अस्मदुक्तरीत्या अध्याहृताख्यातार्थान्वयेऽपि पश्यमृगोधावति इतिवत् एकाख्यातार्थस्य विध्याख्यातार्थे प्रकारतया अन्वयेनापि एकवाक्यतोपपत्तिः। अस्मदुक्तरीत्या अध्याहृत आख्यातार्थ अन्वयेऽपि, अस्मदुक्तरीत्या नाम इदानीं यः द्वितीयः पक्षः उक्तः, पूर्वमेव द्वितीयः पक्षः उक्तः, तत्र अध्याहृत आख्यातार्थे अन्वयः भवतु। तदुत्तरकाले वाक्यैकवाक्यता समर्थ्यते। कथं? पश्य मृगोधावति, पश्य मृगोधावति, मृगोधावति इति पश्य इत्येवम्। इतिवत् एकाख्यातार्थस्य एक आख्यातार्थस्य विध्याख्यातार्थे प्रकारतया अन्वयेन
अत्र मृगो धावति इत्यत्र एकम् आख्यातमस्ति, पश्य इति अत्र अपरम् आख्यातमस्ति। मृगो धावति इति इत्यत्र विद्यमानं यद् आख्यातं धावति इत्यत्र तदर्थः कृतिः सा विद्याख्यातार्थे पश्य इति आख्यातार्थे कृतौ प्रकारतया अन्वयति। धावनानुकूलकृतिकर्मिका कृतिः इत्येवम्। अतः प्रकार विद्याख्यातार्थे प्रकारतया अन्वयेनापि तर्हि मृगकर्तृक धावनकर्मिकाया कृतिः, मृगकर्त्रिका धावनकर्त्रिका धावनकर्मिका मृगकर्त्रिका धावनकर्मिका कृतिः तादृशकृतिकर्मिका दर्शनकर्मिका दर्शनविषयिणी कृतिः विधिविषयः इत्येवम्। एकाख्यातार्थस्य धावति इत्यत्र कृतेः विद्याख्यातार्थे पश्य इत्यत्र अर्थे प्रकारतया अन्वयः वक्तुं शक्यते। अतः एवं रीत्या एकवाक्यत्वम् उपपादयितुं शक्यते किल। अत्र आख्यातद्वयमस्ति चेदपि वाक्यैकवाक्यता एव वक्तव्या भवति। वाक्यैकवाक्यता अङ्गीक्रियते चेदपि पृथक् पृथक् वाक्यत्वं भिन्नवाक्यत्वम् इति अत्र व्यवहारो नास्ति। पूर्वं किमुक्तं वाक्यैकवाक्यता स्वीक्रियते चेदपि वाक्यभेदः अपरिहार्यः एव, भिन्नवाक्यत्वं नापगच्छति इत्येवं यदुक्तं भिन्नवाक्यत्वव्यवहारो नास्ति। पश्य मृगो धावति एकमेव वाक्यमिति जनाः चिन्तयन्ति। प्रामाणिकानां तथा प्रतीतिरस्ति इति चेत् इति प्रश्नः। अतः एकवाक्यत्वम् एतादृशरीत्या अपि उपपादयितुं शक्यते, वाक्यभेदः इदानीं नास्ति इति चेत् आख्यातार्थस्य मुख्यविशेषत्वव्युत्पत्तिभङ्गभयेन स्योनन्ते इतिवत् आख्यातद्वयसत्त्वे भिन्नवाक्यत्वस्यैव आपातात् आख्यातार्थस्य मुख्यविशेषत्वम् इति व्युत्पत्तिरस्ति भावप्रधानः। आख्यातमित्यादि व्युत्पत्ति निरुक्तस्मृत्यनुरोधेन पूर्वं कश्चित् कार्यकरणभावः उक्तः। भावनातिरिक्त आख्यातार्थप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातजन्य भावनोपस्थितिः विशेष सम्बन्धेन विशेषतासम्बन्धेन कारणम् इत्येवं रीत्या कार्यकरणभावः उक्तः। तदनुरोधेन भावनायाः एव मुख्यविशेषत्वं सिद्ध्यति, परिशेषादपि वक्तव्यं भवति, तदपि अस्ति। इत्येवं रीत्या भावनायाः मुख्यविशेषत्वं पूर्वं व्यवस्थापितं, अग्रे च व्यवस्थाप्यते। पूर्वं दिङ्मात्रेण उक्तमस्ति, अग्रे विशेषतः व्यवस्थाप्यते। अतः तादृशमुख्यविशेषत्वव्युत्पत्तेः भङ्गः स्यात् यदि एकस्याः कृतेः आख्यातार्थकृतेः अन्यत्र अन्वयः उच्यते, तद्भङ्गः स्यात्। अतः तद्भङ्गवारणार्थं भिन्नवाक्यत्वमेव अङ्गीकार्यं। तत्र दृष्टान्तः स्योनन्ते सदनं करोमि, तत्र स्योनन्ते सदनं करोमि घृतस्य धारया सुषेवं कल्पयामि तस्मिन् छेद अमृते प्रतिष्ठ व्रीहीणां मेधसुमनस्य मानः इत्यस्ति मन्त्रः। अत्र चत्वारि आख्यातानि वर्तन्ते। स्योनन्ते सदनं करोमि एकं, घृतस्य धारया सुषेवं कल्पयामि द्वितीयं, तस्मिन् छेद तृतीयम्, अमृते प्रतिष्ठ चतुर्थं, व्रीहीणां मेधसुमनस्य मानः। अत्र तावत् भिन्नवाक्यत्वमेव अस्ति। यद्यपि आख्यातद्वयसत्त्वेति लिखितम्, अत्र स्योनन्ते इत्यत्र आख्यातद्वयमिति न चिन्तनीयम्। अन्यत्र सामान्यतः स्योनन्ते इत्यादिषु स्थलेषु यथा भिन्नवाक्यत्वमेव उच्यते, स्योनन्ते सदनं करोमि घृतस्य धारया सुषेवं कल्पयामि इति एकं, तस्मिन् सीद अमृते प्रतिष्ठ व्रीहीणां मेध सुमनस्य मानः इत्यपरम्। इत्येवं
तथा विभागः कल्प्यते तद्वदत्रापि आख्यातद्वयं यद्य वर्तते भिन्नवाक्यत्वमेव अङ्गीकार्यं भवति इत्यापातः। तत्र तर्हि स्योनन्ते सदनं करोमि इत्यत्र वाक्यचतुष्टयं वा इति न चिन्त्यं, तत्र वाक्यद्वयमेव। तदर्थं च युक्त्यन्तरमस्ति इति तदत्र पुनः न विचार्यते। अत्र तु आख्यातद्वयमस्ति इति कृत्वा भिन्नवाक्यत्वं स्यादेव। अन्यथा यदि न स्वीक्रियते प्रयाजाद्यङ्गभावनायाः अपि इति कर्तव्यतात्वेन प्रधानभावनान्वयोपपत्तेः सर्वस्याप्येकवाक्यतापत्तिः भिन्नं वाक्यमित्येव न स्यात्, सार्वमेकमेव वाक्यमिति स्यात्। एकवाक्यतापत्तिः इति भवताम् एकवाक्यत्वम् इष्यते, आपत्तिः इति कथम् उच्यते इति चेत् इष्यते सत्यम्, एकवाक्यतायां सत्यामपि यद् भिन्नं वाक्यत्वमिति व्यवहारः सः नोपपादयितुं शक्यते इत्यभिप्रायः। अयम् अंशः अस्माभिः पूर्वं दृष्टः। इदानीमेव प्रयाजाद्यङ्गभावनायाः समिधो यजति इत्यत्र या भावना अस्ति तस्याः अपि इति कर्तव्यतात्वेन दर्शपौर्णमासाभ्यां सर्गकामो यजेते इत्यत्र भावनायाम् अन्वयः प्रधानभावनायाम् अन्वयः उपपादयितुं शक्यते इति कर्तव्यतात्वसम्बन्धेन। तर्हि सर्वेषाम् एकवाक्यता स्यात् इत्यस्य कः अर्थः? एकवाक्यतायां सत्यां समिधो यजति इति भिन्नं वाक्यमित्येव न स्यात् इत्यभिप्रायः। तर्हि पश्यमृगो धावति इत्यत्र का गतिः इति चेत् तदुच्यते। पश्यमृगो धावति इत्यादौ तु पश्येत्यस्य कर्मान्वयं विना शाब्दबोध अजनकत्वात् युक्तः धावनभावनायाः कर्मत्वेन तस्याम् अन्वयः। पश्यमृगो धावति इत्यस्मिन् स्थले अन्यादृशी गतिरस्ति। अत्र तावत् आख्यातद्वयमस्ति चेदपि एकवाक्यत्वम् इष्यते, एकवाक्यत्वम् इष्यते इत्यस्य कः अर्थः? पश्य इति भिन्नं वाक्यं, मृगो धावति इति भिन्नं वाक्यमिति नेष्यते। भिन्नभिन्नवाक्यत्वमिति व्यवहारः अत्र नास्ति एव, एकवाक्यत्वमित्येव, एकं वाक्यत्वमित्येव तदत्र उपपाद्यते। पश्य इत्यस्य कर्मान्वयं विना शाब्दबोध अजनकत्वात्। विषयाकाङ्क्षा सकर्मकधातूनां कर्मान्वयं विना शाब्दबोधः पर्यवसितो न भवति। तदेव उक्तं, शाब्दबोध अजनकत्वात् युक्तः धावनभावनायाः कर्मत्वेन तस्याम् अन्वयः। धावति इत्यत्र धावनानुकूलभावना अस्ति, तस्याः भावनायाः कर्मतासम्बन्धेन पश्य इत्यत्र अन्वयः वक्तुं शक्यते। अतः स्वारसिकमेकवाक्यत्वम् अस्ति। न हि कर्मान्वयं विना शाब्दबोध अपर्यवसानवत् इतरकारकान्वयं विना तदपर्यवसानं। यदि भवता शाब्दबोध अजनकत्वम् अस्ति कर्मान्वयं विना, अतः तत्र एकमेव वाक्यत्वं स्वीक्रियते, भिन्नं भिन्नं वाक्यत्वमिति न स्वीक्रियते इत्यादि निरूपणं क्रियते। समिधो यजति दर्शपूर्णमासाभ्यां सर्गकामो यजेते इत्यत्रापि तथा भवतु इति कर्तव्यतात्वेन अन्वयं विना शाब्दबोधः अपर्यवसन्नः, तस्मात् तत्र एकवाक्यता स्वीक्रियते। भिन्नं भिन्नम् इति वाक्यत्वं मास्तु, एकवाक्यत्वमेव भवतु इति यदि उच्यते तदर्थं च न हि इत्याद्यारब्धम्। कर्मान्वयं विना शाब्दबोधः अपर्यवसन्नः इति यथा अङ्गीकर्तुं शक्यते, तद्वत् इतरकारकान्वयं विना शाब्दबोधः अपर्यवसन्नः इति तु नियमः नास्ति। करणादिकं नास्ति चेदपि चैत्रः गच्छति, चैत्रः ग्रामं गच्छति इति इत्यस्मात् वाक्ये शाब्दबोधः स्वरसतः भवति, चैत्रः गच्छति इति न भवति। किमर्थं? तत्र सकर्मकधातोः कर्माकाङ्क्षा नियता अस्ति इति कृत्वा पुनः, यतोहि सकर्मक इति कर्म अपेक्षते एव इत्यभिप्रायः। अतः इतरकारकान्वयं विनापि ग्रामं गच्छति इति वक्तुं शक्यते, करणादिकं विना, करणत्वादिकं विना, परन्तु कर्मसम्बन्धं विना तथा न भवति। शाब्दबोध अपर्यवसानमेव तत्र भवति। इतरकारकान्वयं विनापि यदि तदपर्यवसानम् उच्यते तर्हि वाक्यमात्रस्य साकाङ्क्षत्वात् किमपि तत्र उन्नेतुं शक्यते। रामः पद्भ्यां ग्रामं गच्छति, किमर्थम् एतदर्थमित्युच्यते चेत् अस्मिन् काले अस्मिन् देशे इत्येवं पुनः पुनः प्रश्नं कृत्वा किञ्चित् तत्र अस्ति इति साकाङ्क्षतत्वं सर्वदा सम्पादयितुं शक्यते। कदाचिदपि एकं वाक्यमिति न स्यात्। तस्मात् पश्यमृगो धावति इति दृष्टान्तः विषमः अस्ति। अतः यजमानपदमात्रे प्राशस्त्यलक्षणम् अङ्गीकृत्य अध्याहृताख्यातार्थे अन्वयाङ्गीकारे वाक्यभेदापत्तेः। यजमानपदेनैव प्रथमतः गौणीगर्भां, प्रथमतः इति न, शाब्दबोधात् पूर्वं
गौणीगर्भां स्तुतिलक्षणाम् अङ्गीकृत्य प्राशस्त्यलक्षणाम् अङ्गीकृत्य अध्याहृताख्यातार्थे स्वीक्रियते तेन च यजमान प्रस्तरः प्रशस्तः इत्यर्थः सम्पाद्यते पार्ष्ठिकबोधवेलायां तथा सति तस्य च पुनः विधौ अन्वयः स्वीक्रियते तर्हि वाक्यभेदः स्यात् अतः वाक्ये लक्षण स्वीक्रियते इति पक्षः एव समीचीनः एवम् अभिप्रायः अत्र निरूपितः अग्रे व्याख्यानं तदग्रिमकक्षायां भवतु नमस्कारः